ओम आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्येन सवितारथेन देवो जाति भुवनानि सपश्यन् नमः सवित्रे जगदैकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरञ्चि नारायण शङ्करात्मन् यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं तं देवदेवं प्रणमामि सूर्यं पुनन्तु मां तत्सवितुर्वरेण्यं गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे चरणकमलेभ्यो नमः। चन्दनं समर्पयामि त्वाङ्गन्धर्वा अखडौ स्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजाभ्युद्वान्यक्ष्मादमुच्यत चन्दनं समर्पयामि चन्दनस्योपरि अक्षतां समर्पयामि कुलायिनी घृतवती पुरन्धिः स्योने सीदसदने पृथिव्याः अभित्वा रुद्रावसवो गृह्णन्त्विमा ब्रह्मभिः सौभगायाश्विनाध्वर्जुसादयतामि हत्वा हरिद्रादि सकलसौभाग्यमाङ्गलिकद्रव्याणि समर्पयामि ऋतुकालोद्भवपुष्पं समर्पयामि सुमाल्यानि सुगन्धीनि मालत्यादीनि वै प्रभो मया नीतानि पूजार्थं पुष्पाणि प्रतिगृह्यताम् ऋतुकालोद्भवपुष्पं समर्पयामि सायङ्काले नैवेद्यः